ओम पत्नी मनोरमां देहि मनोरथानुसारिणीं तारिणीं दुर्गसंसारसागरस्य कुलोद्भवाम्। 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 ओम पत्नी मनोरमां देहि मनोरथानुसारिणीं तारिणीं दुर्गसंसारसागरस्य कुलोद्भवाम्।
ओम पत्नी मनोरमां देहि मनोरथानुसारिणीं तारिणी दुर्गसंसार सागरस्य कुलोद्भवाम् ओम पत्नी मनोरमां देहि मनोरथानुसारिणीं तारिणी दुर्गसंसार सागरस्य कुलोद्भवाम् ओम पत्नी मनोरमां देहि मनोरथानुसारिणीं तारिणी दुर्गसंसार सागरस्य कुलोद्भवाम् ओम पत्नी मनोरमां देहि मनोरथानुसारिणीं तारिणी दुर्गसंसार सागरस्य कुलोद्भवाम् ओम पत्नी मनोरमां देहि मनोरथानुसारिणीं तारिणी दुर्गसंसार सागरस्य कुलोद्भवाम् ओम पत्नी मनोरमां देहि मनोरथानुसारिणीं तारिणी दुर्गसंसार सागरस्य कुलोद्भवाम् ओम पत्नी मनोरमां देहि मनोरथानुसारिणीं तारिणी दुर्गसंसार सागरस्य कुलोद्भवाम् ओम पत्नी मनोरमां देहि मनोरथानुसारिणीं तारिणी दुर्गसंसार सागरस्य कुलोद्भवाम् ओम पत्नी मनोरमां देहि मनोरथानुसारिणीं तारिणी दुर्गसंसार सागरस्य कुलोद्भवाम् ओम पत्नी मनोरमां देहि मनोरथानुसारिणीं तारिणी दुर्गसंसार सागरस्य कुलोद्भवाम् ओम पत्नी मनोरमां देहि मनोरथानुसारिणीं तारिणी दुर्गसंसार सागरस्य कुलोद्भवाम् ओम पत्नी मनोरमां देहि मनोरथानुसारिणीं तारिणी दुर्गसंसार सागरस्य कुलोद्भवाम् ओम पत्नी मनोरमां देहि मनोरथानुसारिणीं तारिणी दुर्गसंसार सागरस्य कुलोद्भवाम् ओम पत्नी मनोरमां देहि मनोरथानुसारिणीं तारिणी दुर्गसंसार सागरस्य कुलोद्भवाम् ओम पत्नी मनोरमां देहि मनोरथानुसारिणीं तारिणी दुर्गसंसार सागरस्य कुलोद्भवाम् ओम पत्नी मनोरमां देहि मनोरथानुसारिणीं तारिणी दुर्गसंसार सागरस्य कुलोद्भवाम् ओम पत्नी मनोरमां देहि मनोरथानुसारिणीं तारिणी दुर्गसंसार सागरस्य कुलोद्भवाम् ओम पत्नी मनोरमां देहि मनोरथानुसारिणीं तारिणी दुर्गसंसार सागरस्य कुलोद्भवाम् ओम पत्नी मनोरमां देहि मनोरथानुसारिणीं तारिणी दुर्गसंसार सागरस्य कुलोद्भवाम् ओम पत्नी मनोरमां देहि मनोरथानुसारिणीं तारिणी दुर्गसंसार सागरस्य कुलोद्भवाम् ओम पत्नी मनोरमां देहि मनोरथानुसारिणीं तारिणी दुर्गसंसार सागरस्य कुलोद्भवाम् ओम पत्नी मनोरमां देहि मनोरथानुसारिणीं तारिणी दुर्गसंसार सागरस्य कुलोद्भवाम् ओम पत्नी मनोरमां देहि मनोरथानुसारिणीं तारिणी दुर्गसंसार सागरस्य कुलोद्भवाम् ओम पत्नी मनोरमां देहि मनोरथानुसारिणीं तारिणी दुर्गसंसार सागरस्य कुलोद्भवाम् ओम पत्नी मनोरमां देहि मनोरथानुसारिणीं तारिणी दुर्गसंसार सागरस्य कुलोद्भवाम् ओम पत्नी मनोरमां देहि मनोरथानुसारिणीं तारिणी दुर्गसंसार सागरस्य कुलोद्भवाम् ओम पत्नी मनोरमां देहि मनोरथानुसारिणीं तारिणी दुर्गसंसार सागरस्य कुलोद्भवाम् ओम पत्नी मनोरमां देहि मनोरथानुसारिणीं तारिणी दुर्गसंसार सागरस्य कुलोद्भवाम् ओम पत्नी मनोरमां देहि मनोरथानुसारिणीं तारिणी दुर्गसंसार सागरस्य कुलोद्भवाम् ओम पत्नी मनोरमां देहि मनोरथानुसारिणीं तारिणी दुर्गसंसार सागरस्य कुलोद्भवाम् ओम पत्नी मनोरमां देहि मनोरथानुसारिणीं तारिणी दुर्गसंसार सागरस्य कुलोद्भवाम् ओम पत्नी मनोरमां देहि मनोरथानुसारिणीं तारिणी दुर्गसंसार सागरस्य कुलोद्भवाम् ओम पत्नी मनोरमां देहि मनोरथानुसारिणीं तारिणी दुर्गसंसार सागरस्य कुलोद्भवाम् ओम पत्नी मनोरमां देहि मनोरथानुसारिणीं तारिणी दुर्गसंसार सागरस्य कुलोद्भवाम् ओम पत्नी मनोरमां देहि मनोरथानुसारिणीं तारिणी दुर्गसंसार सागरस्य कुलोद्भवाम् ओम पत्नी मनोरमां देहि मनोरथानुसारिणीं तारिणी दुर्गसंसार सागरस्य कुलोद्भवाम् ओम पत्नी मनोरमां देहि मनोरथानुसारिणीं तारिणी दुर्गसंसार सागरस्य कुलोद्भवाम् ओम पत्नी मनोरमां देहि मनोरथानुसारिणीं तारिणी दुर्गसंसार सागरस्य कुलोद्भवाम् ओम पत्नी मनोरमां देहि मनोरथानुसारिणीं तारिणी दुर्गसंसार सागरस्य कुलोद्भवाम् ओम पत्नी मनोरमां देहि मनोरथानुसारिणीं तारिणी दुर्गसंसार सागरस्य कुलोद्भवाम् ओम पत्नी मनोरमां देहि मनोरथानुसारिणीं तारिणी दुर्गसंसार सागरस्य कुलोद्भवाम्
ॐ पत्नी मनोरमां देहि मनोरथानुसारिणीं तारिणीं दुर्गसंसारसागरस्य कुलोद्भवाम् ॐ पत्नी मनोरमां देहि मनोरथानुसारिणीं तारिणीं दुर्गसंसारसागरस्य कुलोद्भवाम् ॐ पत्नी मनोरमां देहि मनोरथानुसारिणीं तारिणीं दुर्गसंसारसागरस्य कुलोद्भवाम् ॐ पत्नी मनोरमां देहि मनोरथानुसारिणीं तारिणीं दुर्गसंसारसागरस्य कुलोद्भवाम् ॐ पत्नी मनोरमां देहि मनोरथानुसारिणीं तारिणीं दुर्गसंसारसागरस्य कुलोद्भवाम् ॐ पत्नी मनोरमां देहि मनोरथानुसारिणीं तारिणीं दुर्गसंसारसागरस्य कुलोद्भवाम् ॐ पत्नी मनोरमां देहि मनोरथानुसारिणीं तारिणीं दुर्गसंसारसागरस्य कुलोद्भवाम् ॐ पत्नी मनोरमां देहि मनोरथानुसारिणीं तारिणीं दुर्गसंसारसागरस्य कुलोद्भवाम् ॐ पत्नी मनोरमां देहि मनोरथानुसारिणीं तारिणीं दुर्गसंसारसागरस्य कुलोद्भवाम् ॐ पत्नी मनोरमां देहि मनोरथानुसारिणीं तारिणीं दुर्गसंसारसागरस्य कुलोद्भवाम् ॐ पत्नी मनोरमां देहि मनोरथानुसारिणीं तारिणीं दुर्गसंसारसागरस्य कुलोद्भवाम् ॐ पत्नी मनोरमां देहि मनोरथानुसारिणीं तारिणीं दुर्गसंसारसागरस्य कुलोद्भवाम् ॐ पत्नी मनोरमां देहि मनोरथानुसारिणीं तारिणीं दुर्गसंसारसागरस्य कुलोद्भवाम् ॐ पत्नी मनोरमां देहि मनोरथानुसारिणीं तारिणीं दुर्गसंसारसागरस्य कुलोद्भवाम् ॐ पत्नी मनोरमां देहि मनोरथानुसारिणीं तारिणीं दुर्गसंसारसागरस्य कुलोद्भवाम् ॐ पत्नी मनोरमां देहि मनोरथानुसारिणीं तारिणीं दुर्गसंसारसागरस्य कुलोद्भवाम् ॐ पत्नी मनोरमां देहि मनोरथानुसारिणीं तारिणीं दुर्गसंसारसागरस्य कुलोद्भवाम् ॐ पत्नी मनोरमां देहि मनोरथानुसारिणीं तारिणीं दुर्गसंसारसागरस्य कुलोद्भवाम् ॐ पत्नी मनोरमां देहि मनोरथानुसारिणीं तारिणीं दुर्गसंसारसागरस्य कुलोद्भवाम् ॐ पत्नी मनोरमां देहि मनोरथानुसारिणीं तारिणीं दुर्गसंसारसागरस्य कुलोद्भवाम् ॐ पत्नी मनोरमां देहि मनोरथानुसारिणीं तारिणीं दुर्गसंसारसागरस्य कुलोद्भवाम् ॐ पत्नी मनोरमां देहि मनोरथानुसारिणीं तारिणीं दुर्गसंसारसागरस्य कुलोद्भवाम् ॐ पत्नी मनोरमां देहि मनोरथानुसारिणीं तारिणीं दुर्गसंसारसागरस्य कुलोद्भवाम् ॐ पत्नी मनोरमां देहि मनोरथानुसारिणीं तारिणीं दुर्गसंसारसागरस्य कुलोद्भवाम् ॐ पत्नी मनोरमां देहि मनोरथानुसारिणीं तारिणीं दुर्गसंसारसागरस्य कुलोद्भवाम् ॐ पत्नी मनोरमां देहि मनोरथानुसारिणीं तारिणीं दुर्गसंसारसागरस्य कुलोद्भवाम् ॐ पत्नी मनोरमां देहि मनोरथानुसारिणीं तारिणीं दुर्गसंसारसागरस्य कुलोद्भवाम् ॐ पत्नी मनोरमां देहि मनोरथानुसारिणीं तारिणीं दुर्गसंसारसागरस्य कुलोद्भवाम् ॐ पत्नी मनोरमां देहि मनोरथानुसारिणीं तारिणीं दुर्गसंसारसागरस्य कुलोद्भवाम् ॐ पत्नी मनोरमां देहि मनोरथानुसारिणीं तारिणीं दुर्गसंसारसागरस्य कुलोद्भवाम् ॐ पत्नी मनोरमां देहि मनोरथानुसारिणीं तारिणीं दुर्गसंसारसागरस्य कुलोद्भवाम्।